सब्सक्राइब करें हमारा ऑफिशियल यूट्यूब चैनल और बेल आइकन दबाकर पाएं सभी नोटिफिकेशन। ॐ श्री गणेशाय नमः। ॐ सरस्वती देव्ये नमः। ॐ महादेवाय नमः। ॐ मंगलं भगवान विष्णु मंगलं गरुडादय मंगलं पुण्डरीकाक्षाय मंगलाय यतनो हरि अतः ॐ केशवाय नमः। ॐ नारायणाय नमः। ॐ माधवाय नमः। हस्तो प्रक्षालनं गोविन्दाय नमो नमः। अतः शुद्धिकरणं ॐ अपवित्र पवित्रो वा सर्वावस्थङ्गतोऽपि वा या समरेत पुण्डरीकाक्षं सज्जा विहन्तराशुचिः। ॐ पुण्डरीकाक्षा पुनातु। ॐ पुण्डरीकाक्षा पुनातु। ॐ पुण्डरीकाक्षा पुनातु। अतः पवित्रधारणम् ॐ पवित्रस्तो वैष्णवो सवितुर्वः परसव उत्पन्नः चित्रेण पवित्रेण सूर्यरश्मिभिः तस्य ते पवित्रपते पवित्रपूतसि यत्कामः पुनेतचकेयम्। अतः विनियोगः ॐ ऋत्विति मन्त्रस्य मेरुपृष्ठऋषिः सूतलं चन्दाकुर्मो देवता आसनशोदिने विनियोगः। अतः पृथ्वीपूजनम् ॐ ऋत्वेतयात्रितालोच देवितं विष्णुनादृतां गञ्जधारे महादेवे पवित्रं कुरु चासनम्। ॐ ऋत्वेदेव्ये नमः। अदारशक्ते नमो नमः। गन्धक्षतपुष्पाणि समर्पयामिः। अथ शिखावन्दनं ॐ चिद्रूपिणि महामाया दिव्यतेजसमन्विते तिष्ठ देवे शिखामध्ये तेजो वृद्धि करोष मे। अतः गुरुध्यानम् ॐ गुरुर्ब्रह्म गुरुर्विष्णु गुरुर्देवो महेश्वरा गुरुर्साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। ॐ अखण्डमण्डलाकारं व्यापतं येन चराचरं तत्पदं दर्शतं येन तस्मै श्रीगुरवे नमः। ॐ ज्ञानमूलं गुरुर्मूर्ति पूजामूलं गुरुपदं मन्त्रमूलं गुरुर्वाक्यं मोक्षमूलं गुरुकृपा। ॐ सद्गुरुप्रमात्मने नमः। गन्धक्षतपुष्पाणि समर्पयामेः। अतः कुलदेवता ध्यानम् ॐ कुलानां शुभदा शन्ता सर्वदा कुलवरदनम् आयुर्बलं यशोदेः कुलदेवाय नमोस्तते। ॐ कुलदेवताभ्यो नमः। गन्धक्षतपुष्पाणि समर्पयामेः। अतः धूपपूजनम् ॐ वनस्पतिरसुतभूत
गंधार्यो गंधोत्तमम् अग्र्या सर्वे देवानां धूपोऽयं प्रतिरेहतम् ॐ धूपाय नमः गन्धक्षतपुष्पाणि समर्पयामहे अतः दीपपूजनम् ॐ शुभं करोतु कल्याणम् आरोग्यं सुखसम्पदाम् आत्म बुद्धि प्रकाशाय दीपज्योति नमोस्तुते ॐ दीपाय नमः गन्धक्षतपुष्पाणि समर्पयामहे अतः सूर्य अर्घ्यम् ॐ ऐ सूर्यसहस्राशो तेजो राशि जगतपते अनुकम्पाय मां भक्तं ज्ञान अर्घ्यं दिवाकर ॐ ऐ सूर्य श्री सूर्यनारायणाय नमः अतः शान्तिपाठः हरिः ॐ भद्रं करणमे कृणुयामदेव भद्रं पशेमाक्षवीर्यत्रः स्थिरैरङ्गे सुष्ठुवाग ससत् नो विर्मचि मयि देवहितं यदायुः शतमिन्नु शरदो वन्दिदेव यदा न चक्रायरचन्दनो नाम पुत्रासो यत्र पितरो भवन्दिमानो मद्यारिकतायुर्गन्धः अदितिदोर् अदितिरन्धर्क्षमदितिर्माता स पिता स पुत्रः विश्वे देव अदितिः पञ्जयन अदितियातमतिदिर्यनित्यं दोः शान्तिरन्धर्क्षगन् शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिविश्वे देवाः शान्तिब्रह्म शान्तिः सर्वगं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेति यतो यतः समीहसे ततो न अभयं कुरु शन्नः गुरुप्रयोगयन्नः पशुभ्यः सुशान्तिर्भवतु ॐ श्रीमन्महागणाधिपतये नमः ॐ लक्ष्मीनारायणाभ्यां नमः ॐ उमामहेश्वराभ्यां नमः ॐ वाणीर्नगरवाभ्यो नमः ॐ शचीपुरन्द्राभ्यो नमः ॐ मातृपितृजनकमलेभ्यो नमः ॐ इष्टदेवताभ्यो नमः ॐ कुलदेवताभ्यो नमः ॐ ग्रामदेवताभ्यो नमः ॐ स्थानदेवताभ्यो नमः ॐ वास्तुदेवताभ्यो नमः ॐ सर्वेभ्यो देवेभ्यो नमः ॐ सर्वेभ्यो ब्राह्मणेभ्यो नमः ॐ सिद्धिबुद्धिसहिताय श्रीमन्महागणाधिपते नमः एतत् करं प्रधानदेवता श्रीशिवकोडीशां सदाशिवाय नमः अतः सङ्कल्पः ॐ विष्णु विष्णुर्विष्णुर् श्रीमद्भगवतो महाप्राणपुरुषोत्तमस्य विष्णुराज्ञाप्रवर्तमानस्य अद्य श्रीब्रह्मणो निदित्य प्रार्थे विष्णुपदे श्रीश्वेद्वाराङ्कुल्पे भीमस्मणमन्त्रे अष्टाविंशतितमे कलियुगे कलिप्रथमचरणे बोधावतारे भोर्लोके जम्बूद्वीपे भारतवर्षे भारतखण्डे आर्यावर्तदेशान्कृते कौमारिकाक्षेत्रे रन्सुनाम्ने ग्रामे श्रीशिवकोडिनाम्ने पुण्यतीरस्थाने परिधावी नाम्ने
नाम्न संवसरे सूर्य उत्तराणे उत्तरगोलाद्गृतो अमगृतो वसंतऋतो मासोत्तमानामासे शुभमासे चैत्रमासे चैत्र शुक्ल पक्षे तृतीयायां तिथोः अमुकवारवा श्राणविता मध्य शुभ चंद्रवारवा श्राणविता मम गोत्र अमुक शर्मणः श्रुति स्मृति पुराणोत्फल प्राप्त्यार्थं विशेषतः स्नातन धर्म प्रचार कार्यु चोला प्राप्त्यार्थं स्वस्थ प्राणिनः कल्याणार्थं श्री शिव कौड़ेशां सदाशिव प्रीत्यार्थं च षोडश उपचार पूजन पूर्वक रुद्र सहित अभिषेक सहितस्य प्रातःकाल रात्रिकं च कारिष्ये तत्रादौ निर्विघ्नतया संसिद्ध्यार्थं महागणपति गौरी स्मरणं ध्यानं सहितं स्वदेवानां शंखघंटादि भोजनं च कारिष्ये अथ श्री गणेशं विकाव्यो पूजनं हरि ओम गणनाय गणपते गवामहे प्रियपते गवामहे निधिनान्तनिधिपते गवामहे वसो मम आमयानि गर्वदमः तमदासि गर्वदमः नमो गणेभ्यो गणपते वचभ्यो नमो नमः भ्रातेभ्यो व्रतपते वचभ्यो नमो नमः घृतेभ्यो घृतस्पते वचभ्यो नमो नमः मेरोपेभ्यो विचरोपेभ्यो नमो नमः ॐ अम्बे अम्बिके अम्बालिके नमः नयति कचन सतस्वकः स्वभद्रिकं कामिलवासनम् ॐ भूर्भुवस्व श्रीगणेशम्बिकाभ्यो नमः गन्धक्षतपुष्पाणि समर्पयामहे ॐ पाद्योपाद्यं हस्तो अर्घ्यं मुखे आत्मनं सर्वाङ्गेषु शरीरे स्नानं जलं समर्पयामहे अतः पञ्चामृतस्नानम् ॐ भञ्जनजः सरस्वतीमपियन्ति सत्रातसः सरस्वती तु पञ्चदासो देशेमवसरित ॐ भूर्भुवस्व श्रीशिवकोडीशां सदाशिवाय नमः श्रीगणेशं विकाभ्यो नमो नमः पञ्चामृतस्नानं समर्पयामि पञ्चामृतस्नानन्तेषु दोदकस्नानं समर्पयामि तदन्ते आचमनं जलं समर्पयामि अतः वस्त्रम् ॐ जुभासुभासः परिवेत आकाशश्रियन् भवति यजमानः तमुदीरासः कवचानन्दे सवाद्यो मनसा देवयन्नः ॐ भूर्भुवस्व श्रीगणेशम्बिकाभ्यो नमः वस्त्रं समर्पयामि वस्त्रान्ते आत्मनं जलं समर्पयामि अतः यज्ञोपवीतम् ॐ यज्ञोपवीतं परमं मेत्रं प्रजापदेयासं वरोसं आयुषमग्रम् प्रतिमाञ्जशुभ्रं यज्ञोपवीतं बलमस्तु तेज ॐ भूर्भुवस्व श्रीगणेशाय नमः यज्ञोपवीतं समर्पयामहे यज्ञोपवीतं ते आचमनं जलं समर्पयामहे अतः उपवस्त्रम्
ॐ सुजातो ज्योतिगाता चरम भरोत्तमा सदसः वासो अग्ने विश्वरूपाय सम्यस विभावसो ॐ भूर्भुवः स्वः श्रीगणेशम्बिकाभ्यो नमः उपवस्त्रं समर्पयामहे उपवस्त्रं देयाचमिदं जलं समर्पयामहे अतः चन्दनं विलेपनम् ॐ श्रीगन्धं चन्दनं देव्यं गन्धाडोसुमनोहरं विलेपनं सुराश्रेष्ठम् चन्दनं प्रतिरेयतम् ॐ भूर्भुवः स्वः श्रीगणेशम्बिकाभ्यो नमः चन्दनं विलेपनं समर्पयामहे अतः अक्षतः ॐ अक्षन्मे मदन्तः व्यवप्रिया अधोकतः अशोकत भावो विप्राणविष्टाय मतियो ज्ञानविन्द्रते हरि ॐ भूर्भुवः स्वः श्रीगणेशम्बिकाभ्यो नमः अक्षतानि समर्पयामहे अतः पुष्पमालः ॐ माल्यादीनि सुगन्धिनि माल्यतदीनि वे प्रभो मयानि तानि पुष्पाणि गृहाणं परमेश्वर ॐ भूर्भुवः स्वः श्रीगणेशम्बिकाभ्यो नमः पुष्पमालं समर्पयामहे अतः दुर्वाङ्कुरं ॐ काण्डात् काण्डा प्रोहन्ति पुरगः पुरगास्परि एवानो दुर्वे प्रतनो सहस्रेण शतेन च ॐ भूर्भुवः स्वः श्रीगणेशाय नमः दुर्वाङ्कुरं समर्पयामहे अतः श्रीगणेशम्बिकाभ्यो प्रार्थना ॐ गजाननं भूतगणादिसेवितं जपेतयम्बो फलचारुवशनम् ॐ शोकविनाशकारकम् नमामि विघ्नेश्वरपादपङ्कजम् ॐ वज्रतुण्डमाकाय सौरकोटिसम्भ्रव निर्विघ्नं कुरु मे देव सर्वकारेषु सर्वदा ॐ सर्वमङ्गलमाङ्गले शिवे सर्वार्थसाधिके शरणे त्र्यम्बके गौरि नारायणि नमोऽस्तुते ॐ भूर्भुवः स्वः श्रीगणेशाय नमः प्रार्थनात्रगन्धक्षतपुष्पाणि समर्पयामि ॐ नदीश्वराय नमः ॐ वीरभद्राय नमः ॐ कुबेराय नमः ॐ कार्तिकाय नमः ॐ कीर्तिमुखाय नमः ॐ सर्वेभ्यो नमः ॐ समस्त तेत्रिशकोटिदेवीदेवताभ्यो नमः एतत्करं प्रधान देवता चिरेशकोटि सांसदाशिवाय नमः अतः शङ्खपूजनम् ॐ मं वञ्जन्याय विद्महे पद्मगर्वाय धीमहि तन्नो शङ्का प्रचोदयात् ॐ शङ्काय नमः गन्धक्षतपुष्पाणि समर्पयामहे अतः घण्टपूजनम् ॐ आगमनार्थतो देवानां गमनार्थतो रक्षसम् आदो घण्टा एवं नित्यं देवता तुम्लाञ्जनम् ॐ घण्टाय नमः
गन्धक्षतपुष्पाणि समर्पयामहे अतः न्यासः ॐ नमः शिवाय हृदयाय नमः ॐ नमः शिवाय शिरसे स्वाहा ॐ नमः शिवाय शिखाय भगत् ॐ नमः शिवाय कवचाय ॐ नमः शिवाय नेत्राय भगत् ॐ नमः शिवाय अस्त्राय पट अतः शिवध्यानम् ॐ ध्यायनेतामये जम्रजतगिरिनिवम् चारुचन्द्रावतम् सं रत्नाजलभूयलाङ्गम् वर्षो मृगवर वेत्यसम्प्रसननम् पद्मासीनम् समन्दासुतिमर्यने व्याजुर्कृतम्बसानम् विश्ववन्दम् विश्ववन्दनम् निखिलवैहरम् पञ्चवक्त्रम् त्रिनेतरम् अम्बर्भव श्रीशुकोडिसां सदाशिवाय नमः ज्ञानार्थे बिल्वपत्रम् समर्पयामहे अतः आवाहनम् हरि ॐ नमस्ते रुद्रमन्यभूतोदैकवे नमः बाहुव्यामुदते नमः ॐ भूर्भुव स्वः श्रीशुकोणिसां सदाशिवाय नमः आवाहनार्थे पुष्पं समर्पयामहे अतः आसनम् ॐ याते रुद्रशिवातनु घोरा पापकाशिनी तयानस्तन्वाशन्दमय गिरिशन्दाभिचाकृषिः ॐ भूर्भुव स्वः श्रीशिवकोडिसां सदाशिवाय नमः आसनार्थे बिल्वपत्रं समर्पयामहे अतः पादम् ॐ यामि गं गिरिशन्दहस्ते विवक्षतवे शिवं गिरितृतं कुरु माहि गं शिवपुरुकं जगत् ॐ भूर्भुव स्वः श्रीशुकोडिसां सदाशिवाय नमः पादुर्पादं जलं समर्पयामहे अतः अर्घ्यम् ॐ शिवेन वचसात्मा गिरिचाचावदामसि यथा नः सर्वविजगजयक्षगं सुमना असत ॐ भूर्भुव स्वः श्रीशुकोडिसां सदाशिवाय नमः अस्तो अर्घ्यं जलं समर्पयामहे अतः आचमनम् ॐ अजवोचदधिमुग्धा प्रथमो देव्यो विकक अयेन्द सर्वाञ्जम्बय सर्वाच यातु धन्योदराचे पराशुभ ॐ भूर्भुव स्वः श्रीशुकोडिसां सदाशिवाय नमः आचमनम् जलं समर्पयामहे अतः स्नानम् ॐ असो यताम्र अरुणत्वमरः सुमङ्गलः ये च न गौरुद्रवितो दिशृतः सहस्राचो वेगायुङ्गेण ईमहे ॐ भूर्भुव स्वः श्रीशुकोडिसां शिवकोडिसां सदाशिवाय नमः स्नानं जलं समर्पयामहे स्नानन्दे आत्मिनं जलं समर्पयामहे अतः मया स्नानम् अम्बयः पृथिव्यम्बयाचदेक पयोदव्यन्तर्घे पयोदः पयस्वतेः प्रदिशः सन्तु मयम् ॐ भूर्भुव स्वः श्रीशुकोडिसां सदाशिवाय नमः पयास्नान्यं समर्पयामहे पयास्नानन्ते शुदोदक्स्नान्यं समर्पयामहे तदन्ते आचमनं जलं समर्पयामहे अतः दधिस्नान्यम् ॐ दधिक्रावण अकारकं जिष्णोरचिवस्य वादिनः स
सर्वनाम गाकत प्राण आजुगं के तारिकत अम्बरवस श्री शुकोडि साम सदाशिवाय नमः दधिस्नान्यं समर्पयामि दधिस्नानं देशदो दक्षिणान्यं समर्पयामि तदन्ते आत्मनं जलं समर्पयामि अतः घृतस्नानम् ॐ घृतं मिमिके घृतमस्य यो निर्घृते श्रुतो घृतं वच दामानुजपदाम वः मादयस्वाहा कृतं वृषभवखे अव्यम् ॐ भूर्भुवस्व श्री शिवकोडि सां सदाशिवाय नमः घृतस्नान्यं समर्पयामि घृतस्नानं देशदो दक्षिणान्यं समर्पयामि तदन्ते आत्मनं जलं समर्पयामि अतः मधुस्नानम् ॐ मधुवातारिताय ते मधु करन्ति सिन्धवः माध्वेन सन्दवकदेः मधु नक्तामक्ताकसो मधु मत्पार्थिव गङ्गरजः मधु द्योरस्तु नः पिता मधुमानो वनस्पति मधुमा अस्तु सूर्यः माध्वेर्गर्वो भवन्तु नः ॐ भूर्भुवस्व श्री शिवकोडि सां सदाशिवाय नमः मधुस्नान्यं समर्पयामि मधुस्नानं देशदो दक्षिणान्यं समर्पयामि तदन्ते आत्मनं जलं समर्पयामि अतः शर्करास्नान्यम् ॐ अपगं रस्मदस्कं सौरसन्दागं समाहितम् अपगं रससयोरसम्भो गृहनामयुतमम् उपयाम गृहणितो सिन्धुराय त्वायुजं गृहनाम एकते यो निरिन्दराय त्वायुषतमम् अम्बुर्ववस्व श्री शिवकोडि सां सदाशिवाय नमः शर्करासनान्यं समर्पयामि शर्करासनानं देशदो दक्षिणान्यं समर्पयामि तदन्ते आत्मनं जलं समर्पयामि अतः पञ्चामृतस्नान्यम् ॐ भञ्जनदः सरस्वतीमपि अन्ये सद्रातसः सरस्वती तो पञ्चदासो देशे भवसरिता अम्बुर्भवस्व श्री शिवकोडि सां सदाशिवाय नमः पञ्चामृतस्नान्यं समर्पयामि पञ्चामृतस्नानं देशदो दक्षिणान्यं समर्पयामि तदन्ते आत्मनं जलं समर्पयामि अतः फलो दक्षिणान्यम् ॐ जाः फलनीर आफल अपुष्पाया च पुष्पाणि बृहस्पते प्रशस्तासान मञ्चन्दगंहसः ॐ भूर्भुवस्व श्री शिवकोडि सां सदाशिवाय नमः फलो दक्षिणान्यं समर्पयामि फलो दक्षिणानन्ते चतो दक्षिणान्यं समर्पयामि तदन्ते आत्मनं जलं समर्पयामि गतः गन्धो दक्षिणान्यम् ॐ आगोचुनाते आगोचुः प्रत्यतम्बुरिकापरः गन्धस्य सोममवतु मदाय रसो अच्युतः ॐ भूर्भुवस्व श्री शिवकोडि सां सदाशिवाय नमः गन्धो दक्षिणान्यं समर्पयामि गन्धो दक्षिणानं देशदो दक्षिणान्यं समर्पयामि तदन्ते आत्मनं जलं समर्पयामि अतः विजो दक्षिणान्यम् ॐ विजन्दनः कवर्जन वैशल्यवानवम् उत अनिशन्न सजायिकवापुरचानिकङ्गुतिः ॐ भूर्भुवस्व
श्री शिवकोडीसां सदाशिवाय नमः विजयदक्षिणान्यं समर्पयामि विजयदक्षिणानन्दे चतुर्दक्षिणान्यं समर्पयामि तदन्ते आत्मनं जलं समर्पयामि अतः शुद्धोदक्षिणान्यं अहं शुद्धबालः सर्वशुद्धबालो मणिबालसाश्विनः श्वेताः चेतक्यो अनसे रुद्राय पशुपतेयकर्णजयम् अलिप्तरुद्रनवरूपाः पार्यण्यः अम्बर्भव स्व श्रीशिवकोडीसां सदाशिवाय नमः शुद्धोदक्षिणान्यं समर्पयामि शुद्धोदक्षिणानन्दे आत्मनं जलं समर्पयामि अतः महाभिषेकः अम्बर्भव स्व हरि ओम नमस्ते रुद्रमन्नमौतोदैकवे नमः बाहुव्यामुदते नमः याते रुद्रशिवातनोरघोर पापकाचिनिदयान सन्वाचन्दमय गिरिचन्दाविचाकचेः यामि गङ्गिरिचन्दहस्ते विवेकसवे शिवं गिरिद्रदङ्गुरुमाहि गुञ्जे पुरगञ्जगत शिवेन वचसा त्वा गिरिचा च वदामसि यथा नः सर्वमिदगदयक्षमण असत अथवोच दधि विक्ता प्रथमोदेभ्यो विकक अहिंस सर्वाञ्जं वयं सर्वा च जातु धन्योजराजे पराशुव असोयसाम्रो अरुणोत्पव्रो समङ्गलः ये च न गो रुद्रा अवितो दक्षजृतः सहस्राशो वेकायुङ्गीमहे असो यो वसर्पति नीलग्रीवभिलाहितः उदीनं गोप अदृशन्नु दृशन्नुदार्यः सदृशो मृडयाति नः नमस्तु नीलग्रीवाय सहस्राकाय मेडुके अतो जे असद्वानोऽहं देवैकरन् नमः प्रमञ्चदन्वन्पयोरतो याम याचते हसैकवः परता भगवो वप वियन्दनः कवदिनो विचल्यो वानव अनेशन्नसयायिकवाभुरचानकङ्गदेः यादे तिरुमिडुकशम्मसेवते धनु दयास्मन् विशुतमया परिभुजा परिते तन्मनु हे तिरस्मान् विनक्तु विश्वतः अतो यैकुदशवारे अस्मन्न देहितम् अवतदनुशुभगौ सहस्राचते कुदे न चिरचल्यानाम का शिवो न सुमन भव नमसायुधायाना तथाय दृचन्मे उवाप्यामुतते नमो बाहुव्यन्दवदन्मने मानो मन्दमतमानो अर्वकं मानो क्यन्दमतमानो उकितं मानो मदेः पितरं मातरं मानः प्रियासन्वोरुदरीरिकः मानसोके तन्मान आजुकिमानो गोकुमानो अस्मे करीरिकः मानो वीरान् रुद्रवामिनो बलिर्विमन्दः स्वतमि स्वाहवामहे ॐ त्र्यम्बकुञ्जयामहे सुगन्धं पुष्टिवर्धनम् उर्वारकमिव वन्दनान् मृत्योर्मुक्षीयमामृतात् ॐ नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मास्कराय च नमः शिवाय च शिवतराय च
ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात्। ॐ नमः पार्वतीपते हर हर महादेव। ॐ भूर्भुवस्व श्रीशिवकोटिशां सदाशिवाय नमः। महाभिषेकान्ते आत्मनियं जलं समर्पयामि अतः वस्त्रम्। ॐ असो यो वसर्वति नीलग्रीवो विलहितः उतेनं गोपा अदृशन्नु दृशन्नु दार्यः सदृशो मृणयाति नः। ॐ भूर्भुवस्व श्रीशिवकोटिशां सदाशिवाय नमः। वस्त्रं समर्पयामि वस्त्रन्ते आत्मनं जलं समर्पयामि अतः यज्ञोपवीतम्। ॐ नमः सुनीलग्रीवाय सहस्राकाय मेढके अतो जे असत्वानो हन्देव करं नमः। ॐ भूर्भुवस्व श्रीशिवकोटिशां सदाशिवाय नमः। यज्ञोपवीतं समर्पयामि यज्ञोपवीतं ते आत्मनं जलं समर्पयामि अतः उपवस्त्रम्। ॐ सुजातो ज्योतिका सा चर्म भरोतमा सदसाः वासो अग्निविश्वरूपाय संवयस विवावसो। ॐ भूर्भुवस्व श्रीशिवकोटिशां सदाशिवाय नमः। उपवस्त्रं समर्पयामि उपवस्त्रं ते आत्मनं जलं समर्पयामि अतः चन्दनं विलेपनम्। ॐ प्रमञ्चदन्वन्पयोरत्योयाम याचते हसैकवः पराता भगवो वप। ॐ भूर्भुवस्व श्रीशिवकोटिशां सदाशिवाय नमः। चन्दनं विलेपनं समर्पयामि अतः भस्मः। ॐ त्रायुकं जमदग्ने कशवसद्रायुकं यदेभिकोद्रायुकं तन्नो असुद्रायुकम्। ॐ भूर्भुवस्व श्रीशिवकोटिशां सदाशिवाय नमः। भस्मं विलेपनं समर्पयामि अतः अक्षितः। ॐ बृहच मे यावाच मे माचाच मे तिलाच मे मुग्धाच मे कल्वाच मे प्रज्ञवाच मे नावाच मे श्यामाच मे निवाराच मे गोधूमाच मे मसुराच मे जग्नेन कल्पन्दम्। ॐ भूर्भुवस्व श्रीशिवकोटिशां सदाशिवाय नमः। अक्षतानि समर्पयामि अतः पुष्पमालः। ॐ विजन्दनः कवर्दनं शल्लोपानवाम् उत अनेशन्नतया इकवाभुरशानिकञ्जलिः। ॐ माल्यादीनि सुगन्धने माल्यतदीनि मे प्रभो मयानि तानि पुष्पाणि गहनं परमेश्वरा। ॐ भूर्भुवस्व श्रीशिवकोटिशां सदाशिवाय नमः। पुष्पमालं समर्पयामि अतः बिल्वपत्रम्। ॐ नमो विल्मने च कवचने च नमः ब्रह्मणे च वरुतने च नमः श्रोताय च श्रुतसेनाय च नमः द्वन्द्वव्याय च अनन्याय च। ॐ त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रितायदं त्रियणं वापसंहारं बिल्वपत्रं शिवर्वणम्। ॐ अखण्डे बिल्वपत्रे च पूजये शिवचञ्जरं कोटिकन्या महादानं बिल्वपत्रं शिवर्पणम्। ॐ भूर्भुवस्व श्रीशिवकोटिशां सदाशिवाय नमः।
बिल्वपत्राणि समर्पयामि अतः दुर्वाक्योरं ॐ काण्डात् काण्डा प्रहन्ति पुरकः पुरकास्परि एव नो दुर्वे प्रतनो सहस्रेण च तेन च ॐ पूर्ववासः श्रीशिवकोडिसां सदाशिवायै नमः दुर्वाक्योरं समर्पयामि अतः सुगन्धितद्रव्यम् ॐ त्र्यम्बकं जयामहे सुगन्धं भुजिवर्धनम् उर्वारुकमिव वन्दनान् मृतोर्मुक्तेयमामृतात् ॐ पूर्ववासः श्रीशिवकोडिसां सदाशिवाय नमः सुगन्धितद्रव्यं समर्पयामहे अतः नानापरिमलद्रव्यम् ॐ अहिर्भवगे प्रयतेवं जया हेतिं परिवाजमानः अस्तग्नो विश्वयुनान् विद्वान् पुमानपुमागं सम्परिवातु विश्वतः ॐ पूर्ववासः श्रीशिवकोडिसां सदाशिवाये नमः नानापरिमलद्रव्यम् अबीरं गलालं समर्पयामहे अतः सन्दूरम् ॐ सन्दूरं शोभनं रक्तं सौभाग्यं सुखवरदनं शोभदं कामदं चैव सन्दूरं प्रतिरेजतम् ॐ पूर्ववासः श्रीशिवकोडिसां सदाशिवाये नमः सन्दूरं समर्पयामहे अतः धूपम् ॐ जाते तिर्मिडुकशं हसे भवते धनुः दयास्मन् विश्वतमया परिभुज ॐ पूर्ववासः श्रीशिवकोडिसां सदाशिवाय नमः धूपम् अग्रपयामहे अतः दीपम् ॐ भरिते दन्वनो हे तिर्समान् बृणक्तो विश्वतः अतो यैकोदशवारे अस्मन्नदेहितम् ॐ पूर्ववासः श्रीशिवकोडिसां सदाशिवाय नमः दीपं दर्शयामहे अतः निवेद्यम् ॐ अवततनुशुभकं सहस्राचते कुदे नचिरशल्यानामकाशिवो नः सुमना भव ॐ नाभ्या आसीदन्तरिक्षकं श्रेष्णोदोः संवतत पदं भूमिदिशः श्रोता तथा लोकान् अकल्पयन्नः ॐ पूर्ववासः श्रीशिवकोडिसां सदाशिवाय नमः नैवेद्यं समर्पयामहे नैवेद्यं देयात्मनं जलं समर्पयामहे ॐ प्राणाय स्वाहा ॐ अपानाय स्वाहा ॐ व्यानाय स्वाहा ॐ उदानाय स्वाहा ॐ समानाय स्वाहा अथ ऋतुफलम् ॐ जाहाफलनीरापल अपुष्पाया च पुष्पाणिः बृहस्पति प्रसस्तासानामञ्जन्द्वागुंहसः ॐ पूर्ववासः श्रीशिवकोडिसां सदाशिवाय नमः ऋतुफलानि समर्पयामहे मतः ताम्बूलम् नमस्तायुधायानाथताय दृशन्मे उभाभ्यामुतते नमो बाहुव्यन्तवदन्वने ॐ पूर्ववासः श्रीशिवकोडिसां सदाशिवाय नमः भगवासन्ते ताम्बूलं समर्पयामहे सभी भक्त तीन बार उच्च स्वर में ओम का उच्चारण करेंगे
ఘాటయం భోజనం జ్వాలామాలినే నమః హ్రీం రత్నేశ్వరియే నమః ఓం ఆరాత్రి పార్థివ వంగ్రజ పితుర్ప్రాయిధామ విదివ సదగం శివృహతి వితిష్ట సాత్వేగం వర్తతే తమః ఓం స్నానం గంధక్షత పుష్పాణి సమర్పయామి ఓం రత్ మే గురుయే కో వందన ద్వితీయే ఆది గణేష్ తృతీయే సిమరాచారదా సవదేకారి కరూ మే సదా భవానీ కే దాయిని గౌరీపుత్ర గణేష్ సవిదేవ రక్షా కరే మహేష్ బోలో గణపతి మహారాజ కే జై గణేష్ జై గణేష్ జై గణేష్ దేవా మాతాయే పార్వతే పితామహ దేవా జై గణేష్ జై గణేష్ జై గణేష్ దేవా మాతాయే పార్వతే పితామహ దేవా सब्सक्राइब करें हमारा ऑफिशियल यूट्यूब चैनल और बेल आइकन दबाकर पाएं सभी नोटिफिकेशन।